श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः धान्यलक्ष्मी नमस्तेऽस्तु दानशीलस्वरूपिणी श्रियं देहि गृहं देहि व्रीहि देहि धनेश्वरी ॐ ह्रीं श्रीं ह्रीं धान्यलक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः धान्यलक्ष्मी नमस्तेऽस्तु दानशीलस्वरूपिणी श्रियं देहि गृहं देहि व्रीहि देहि धनेश्वरी ॐ ह्रीं श्रीं ह्रीं धान्यलक्ष्म्यै नमः।